शाय गोविंदाय नमो नमः। कृष्णं वंदे मंथपाशधरं दिव्यार्भकाकृतिं शिखाबन्धत्रयोपेतं भैष्मीमध्वकरार्चितम्। एतद् न भवति। अतः इदानीं जन्मादिकरणे पुनः ब्रह्मणः लक्षणं पुनः असाधारणधर्मं वचनम् इतरभेद अनुमापकं वा लक्षणम् न च जगज्जन्मादिकर्तृत्वम् एतज्जीवे सम्भवति तस्य तत्र असामर्थ्यात् इति निरूपयति इतरव्यपदेशादित्यादिना। अत एव जीवाद् भेदश्च अनुमीयते। तत्र ननु पूर्वत्र इति ह्यः दृष्टं किल। 56 भवतां पुस्तकेपि 56 वा? 56 समीचीनम्। अन्तिमवाक्यम् अन्तिम न च उपलब्धं वा? न च जगज्जन्मादिकर्तृत्वम् एतज्जीवे सम्भवति अतः असाधारणधर्मः लक्षणं भवति। असाधारणधर्मः लक्षणम् असाधारणधर्मः लक्षणम्। एवञ्च गोः सास्नादिमत्वम् असाधारणधर्मः भवति। गोः सास्नादिमत्वम् असाधारणधर्मः भवति। अतः गोः लक्षणम् असाधारणधर्मः सास्नादिमत्वं भवति। यतः लक्षणस्य लक्षणं किम्? असाधारणधर्मो धर्मो लक्षणम्। एवञ्च शास्त्रादिमत्वं गोः असाधारणधर्मः भवति। इतरत्र कुत्रापि न दृश्यते, केवलं गवि दृश्यते। अतः गोः लक्षणं शास्त्रादिमत्वं भवति। कुतः? लक्षणस्य लक्षणमपि तदेव। असाधारणधर्मो लक्षणं भवति। एवञ्च असाधारणधर्मः वर्तते शास्त्रादिमत्वम्, अतः शास्त्रादिमत्वं गोः लक्षणं भवति। एवञ्च लक्षणस्य लक्षणं किम् इति चेत् असाधारणधर्मः लक्षणं, परन्तु तस्य विस्तारस्तु प्रमाणपद्धतौ उक्तम्। यो धर्मः लक्ष्ये व्याप्त्या वर्तते न वर्तते च अन्यत्र सः धर्मः लक्षणम् इति। अतिव्याप्ति अव्याप्ति असंभवादिरहितं लक्षणं भवति। अतिव्याप्तिदोषः न भवेत्, अव्याप्तिदोषः असंभवदोषः न भवेत्, तदेव लक्षणं भवति। लक्षणस्य लक्षणं किम्? यो यः यो व्याप्त्या वर्तते, यो धर्मः लक्ष्ये व्याप्त्या वर्तते न वर्तते च अन्यत्र सः धर्मः लक्षणम्। अस्य अर्थः कः? यावल्लक्ष्यवृत्तित्वे सति यावदलक्ष्य अवृत्तित्वम्, यावल्लक्ष्यवृत्तित्वे सति यावदलक्ष्य अवृत्तित्वं लक्षणस्य लक्षणम्। इदानीं गोः शास्त्रादिमत्वं लक्षणम् इति। गोः लक्षणं शास्त्रादिमत्वम्। इदं लक्षणं भवितुमर्हति वा न वा? अलक्षणं भवितुमर्हति। इदम् एकं लक्षणमेव। कुतः इति चेत् यावल्लक्ष्यवृत्तित्वं वर्तते, यावदलक्ष्य अवृत्तित्वं भवेत्। यावल्लक्ष्यवृत्तित्वं नाम यावत् इत्यस्य सकल इत्यर्थः।
सकललक्ष्यवृत्तित्वे सति सकल अलक्ष्य आवृत्तित्वम् इति लक्षणम्। एवञ्च गोः सास्नादिमत्वं लक्षणं भवति। सास्नादिमत्वं सकललक्ष्येषु सास्नादिमत्वं वर्तते। सकललक्ष्यं नाम सकलगोपदार्थः। या या गौः भवति तत्र सर्वत्रापि सास्नादिमत्वं वर्तते। अतः सकललक्ष्येषु यस्य लक्षणम् उच्यते तल्लक्ष्यम्। इदानीं कस्य लक्षणम् उच्यते? गोः लक्षणम् उच्यते अस्माभिः। गोः किं लक्षणं? सास्नादिमत्वं। सस्नादि आदि किमर्थं? गलकम्बलादिमत्वं। सास्ना गलः कम्बलम् इत्यादिकम् उच्यते। गलकम्बलादिमत्वं सास्नादिमत्वम् आदिपदेन। सास्ना न केवलं सास्ना एव गलकम्बलादिकं भवेत् इति। गलकम्बलादिकं गल गल इत्यस्य अत्र भवति एवं क्रमेण एवं सञ्चरति तत् गलकम्बलम् इत्युच्यते तस्य कम्बलम्। अतः सास्ना गलकम्बलादिमत्वं गोः लक्षणम्। अर्थात् गवि गोपदार्थे यत् असाधारणरूपेण वर्तते तद् लक्षणं भवति, अन्यत्र न भवेत्। अनन्तरं च एतद् सास्नादिमत्वं कुत्र भवेत्? सर्वत्रापि भवेत्, सकलगोपदार्थेषु भवेत्। एवञ्च यावल्लक्ष्यवृत्तित्वे सति यावदलक्ष्य आवृत्तित्वं लक्षणं। यावल्लक्ष्यं नाम सकललक्ष्यं। सकललक्ष्येषु अर्थात् सकलगोपदार्थेषु इदं लक्षणं वर्तते। किं लक्षणं? सास्नादिमत्वम् इदं लक्षणं वर्तते। अतः सकललक्ष्यवृत्तित्वम् आगतं। सकल अलक्ष्य आवृत्तित्वं वक्तव्यं। सकल अलक्ष्यं न सकल अलक्ष्यम् इति कुतः उच्यते? अलक्ष्य आवृत्तित्वम् इति एतावदेव यदि उच्यते तर्हि अलक्ष्यं नाम इदानीं शृङ्गित्वं लक्षणम् इति गोः उच्यते। कदाचित् शृङ्गित्वं गोः लक्षणम् इति यदि उच्यते, शृङ्गित्वं नाम शृङ्गवत्वं यदि लक्षणम् इति उच्यते, तदपि किं भवति? सकलगोवृत्तित्वं वर्तते। सकलगोषु शृङ्गित्वं वर्तते, परन्तु सकल यावद् अलक्ष्य आवृत्तित्वम् आवश्यकम्। अलक्ष्य आवृत्तित्वं वर्तते। गोभिन्नं गौः लक्ष्यं। गोभिन्नपदार्थाः सर्वे अलक्ष्यभूताः। तत्र गोभिन्नपदार्थः कः? शशः। शशः भवति, अथवा अश्वः भवति। अश्वस्य शृङ्गः नास्ति। एवञ्च अलक्ष्ये अश्वे शृङ्गित्वं नास्ति। एवञ्च अलक्ष्य आवृत्तित्वमपि वर्तते। अतः गोः शृङ्गित्वं लक्षणं भवेत् इति प्रचलति। अतः किमुच्यते? अतः किञ्चिल् अलक्ष्य आवृत्तित्वम् इति नार्थः, सकल अलक्ष्य आवृत्तित्वम् इति उच्यते। सकल अलक्ष्येषु महिषादिकमपि वर्तते। महिषे शृङ्गित्वं वर्तते। अतः सकल अलक्ष्य आवृत्तित्वं शृङ्गित्वे नास्ति। अतः सकल अलक्ष्य आवृत्तित्वम् इति वक्तव्यम्। प्रथमदले सकललक्ष्यवृत्तित्वम् इति कुतः? लक्ष्यं किं? गौः। लक्ष्यवृत्तित्वं किञ्चिल्लक्ष्यवृत्तित्वम् इत्येव वक्तुं शक्यते। सकल इति पदं कुतः इति चेत् तर्हि गोः कपिलत्वं लक्षणम् इति उच्यते। गोः कपिलत्वं। कपिलत्वं नाम कपिलवर्णविशेषः। यदि कपिलत्वं गोः लक्षणम् इति उच्यते, तत्पुनः कपिलगोषु कपिलत्वं वर्तते।
अलक्ष्येषु कुत्रापि कपिलत्वं नास्ति। गवि यत् कपिलत्वं वर्तते तत् कपिलत्वम् अन्यत्र कुत्रापि नास्ति। अतः सकल अलक्ष्य आवृत्तित्वं वर्तते, किञ्चिल्लक्ष्यवृत्तित्वं वर्तते। श्वेतगोषु श्वेतगोषु नीलगोषु कपिलत्वं नास्ति। अतः अतः कपिलत्वं गोः लक्षणं भवेत्। अतः तद्वारणार्थं सकललक्ष्यवृत्तित्वम् इति वक्तव्यम्। एवञ्च सकललक्ष्येषु श्वेतगावः वर्तन्ते, नीलगावः वर्तन्ते, रक्तगावः वर्तन्ते। तेषु तेषु शबलत्वम् अथवा कपिलत्वं नास्ति। अतः कपिलत्वं लक्षणं भवितुं नार्हति, शृङ्गित्वमपि लक्षणं भवितुं नार्हति। शास्त्रादिमत्वम् इत्येव वक्तव्यं। शास्त्रादिमत्वं पुनः रक्तगोषु, नीलगोषु, श्वेतगोषु इति सर्वत्र गोषु शास्त्रादिमत्वं वर्तते। अतः सकललक्ष्यवृत्तित्वं वर्तते। यावदलक्ष्य आवृत्तित्वं सकल अलक्ष्य आवृत्तित्वमपि वर्तते इति अत्र लक्षणसमन्वयः भवति इति तत्रापि विचारः कृतः प्रमाणपद्धतिग्रन्थे, जैतीर्थीयप्रमाणपद्धतिग्रन्थे। ज्ञातं वा? परन्तु तर्कसङ्ग्रहे अपि अस्ति। तर्कसङ्ग्रहे लक्षणस्य लक्षणं वर्तते, अन्यद्वर्तते, किञ्चित् वर्तते अन्यत्। अत्र समीचीनतया उक्तम्। अनन्तरम् अस्माकं मते कथं? तार्किकमतरीत्या एतत् समीचीनं भवति, अस्मन्मते एतद् न भवति। यतः अस्मन्मते भिन्नाश्च भिन्नधर्माश्च पदार्थाः निखिला अपि इति वर्तते। एकैकोऽपि पदार्थः भिन्नः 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 एव। एतत् पुस्तके सहस्राधिकपुटानि सन्ति, परन्तु तेषु सर्वेष्वपि पुटेषु एकस्मात् अपरस्मिन् भेदः वर्तते। भेदः वर्तते एव। एकस्मिन् वृक्षे लक्षाधिकपर्णानि भवन्ति, पत्राणि भवन्ति। तेषु पर्णेष्वपि प्रतिपर्णम् अन्यस्मात् भिद्यते। अतः भिन्नाश्च भिन्नधर्माश्च। एवञ्च शास्त्रादिमत्वं गोर्लक्षणम् इति यदि उच्यते, एतस्मिन् गवि यत् शास्त्रादिमत्वं वर्तते तदत्रैव वर्तते। अन्यस्मिन् गवि अन्यासां गवि अन्यदेव शास्त्रादिमत्वं वर्तते। एतत् शास्त्रादिमत्वं तत्र कुतः आगच्छति? एवं किल? अस्माकं समीपे यत् अस्माकं समीपे इदानीं धनं वर्तते, एतद् धनं लक्षणम् इति उक्तं चेत् अन्यत्र कथं भवति? एतद् धनं मत्समीपे भवति किल? भिन्नाश्च भिन्नधर्माश्च। अतः यां कामपि गां स्वीकृत्य एतद् गवि यत् शास्त्रादिमत्वं वर्तते तद् लक्षणम् इति यदि कथ्यते, तर्हि इदं शास्त्रादिमत्वम् एतस्मिन् गवि वर्तते, एतस्यां गवि वर्तते। अन्यत्र कुत्रापि गोषु इदं शास्त्रादिमत्वं न भवति। तत्र शास्त्रादिमत्वं वर्तते वा न वा? तत्रापि वर्तते, परन्तु ये भिन्नाश्च भिन्नधर्माश्च पदार्थ इयं गौः सा गौः किम् एकैव? नैव एका। अतः तद्गतपदार्थेष्वपि तद्गतधर्मेष्वपि भेदः भवत्येव। अतः इदं शास्त्रादिमत्वम् एतस्यां गवि वर्तते, तद्गवि कथं भवितुमर्हति? अतः सकलगोषु यावल्लक्ष्यवृत्तित्वम् इति उक्तं किल, सकलगोषु शास्त्रादिमत्वं वर्तते, शबलत्वं न भवति इति, कपिलत्वं न भवति इति उच्यते किल। शास्त्रादिमत्वमपि
ये एकशास्त्रादिमत्वं सकलकोश न भवत्येव तार्किकमते इदं सङ्गच्छते यतः शास्त्रादिमत्वं नाम जातिः पुस्तकत्वं जातिः पुस्तकत्वं जातिः कुत्र वर्तते जगति विद्यमानेषु सर्वेषु पुस्तकेषु एकैव पुस्तकत्वं वर्तते नित्यम् एकमनेकानुगतं सामान्यम् इति तार्किकैः सामान्यस्य लक्षणम् अङ्गीकृतं नित्यम् एकम् अनेकेषु पदार्थेषु समवायसम्बन्धेन विद्यमानत्वम् एवञ्च घटत्वम् अथवा पुस्तकत्वं पुस्तकत्वम् एकमेव नित्यं पुस्तकत्वस्य नाशः न भवति यद्यपि इदं पुस्तकं दग्धं स्यात् अथापि तद्गतपुस्तकत्वं न गतं भवति तत्र एतस्मिन् पुस्तके पुस्तकत्वं वर्तते यतः अत्र तत्र अन्यत्र सर्वेष्वपि पुस्तकेषु एकैव पुस्तकत्वं वर्तते नित्यम् एवञ्च नित्यम् एकम् अनेकेषु पुस्तकेषु समवायसम्बन्धेन वर्तमानत्वम् अनुगतत्वं न यतः जातिः द्रव्ये समवायसम्बन्धेन भवति कुतः जातिव्यक्त्योः समवायः इत्यङ्गीकारात् गुणगुणिनोः समवायः अवयव अवयविनोः समवायः जातिव्यक्त्योः समवायः नित्यधर्मविशेषयोः समवायः गुणगुणिनोः समवायः इति समवायः पञ्चसु स्थलेषु समवायसम्बन्धः अङ्गीकृतः गुणगुणिनोः समवायः अत्र रूपं वर्तते केन सम्बन्धेन समवायसम्बन्धेन वर्तते एवम् अवयव अवयविनोः समवायः घटे द्वौ कपालौ वर्तेते तयोः कपालयोः घटे वर्तमानत्वं केन सम्बन्धेन समवायसम्बन्धेन एवञ्च अवयव अवयविनोः समवायः गुणगुणिनोः समवायः जातिव्यक्त्योः समवायः घटे घटत्वं वर्तते केन सम्बन्धेन समवायसम्बन्धेन एवञ्च जातेः व्यक्तेश्च घटरूपव्यक्तेश्च समवायसम्बन्धः अङ्गीकृतः एवञ्च जातिव्यक्त्योः समवायः नित्यद्रव्यविशेषयोः समवायः नित्यद्रव्येषु परमाणुषु परमाणवः नित्याः अनन्तरम् आकाशः नित्यं कालः नित्यम् इत्यत्र सर्वत्रापि विशेषः वर्तते एवञ्च विशेषः कुत्र वर्तते परमाणुषु वर्तते परमाणुषु विशेषः केन सम्बन्धेन वर्तते समवायसम्बन्धेन वर्तते यतः नित्यद्रव्यस्य विशेषस्य च समवायसम्बन्धः इति गुणगुणिनोः समवायः अवयव अवयविनोः समवायः जातिव्यक्त्योः समवायः नित्यद्रव्यविशेषयोः समवायः इति समवायसम्बन्धः अङ्गीकृतः अतः शास्त्रादिमत्वं यदि जातिर्भवति तर्हि शास्त्रादिमत्वजातिः सर्वत्रापि गोषु एकैव शास्त्रादिमत्वं भवितुमर्हति परन्तु अस्मत् सिद्धान्ते व्याससिद्धान्ते जातिः नैव अङ्गीकृता नैव अङ्गीक्रियते अस्माभिः जातिः इति सर्वत्र उच्यते अस्माभिः परन्तु नैव अङ्गीक्रियते शास्त्रे अत्रैव अनेनैव महोदयेन अत्रापि खण्डनं कृतं जातेः खण्डनं कृतं द्वितीयाध्याये द्वितीयपादे समयपादः इति भवति अत्र समयपादे नैयायिकमतस्य खण्डनं क्रियते समवायः नैव अस्माभिः अङ्गीक्रियते समवायः नैव अङ्गीक्रियते यदि समवायः एव नैव अङ्गीक्रियते तर्हि समवायसम्बन्धेन घटत्वं घटे वर्तते इति कुतो वा अङ्गीक्रियते अत्र तदेव सूत्रं तदेव वर्तते ओम समवाय असंभवात् ओम इत्येव सूत्रं यतः सूत्रमेव वर्तते ओम महद्दीर्घवद्वा ह्रस्वपरिमण्डलाभ्याम् ओम इति परमाणोः अणुत्वं यदुच्यते तन्नाङ्गीक्रियते अस्माभिः
तस्य खण्डनं व्यासेन क्रियते समयपादे तदेव क्रियते अतीव कष्टं तत् तत्र अन्येषां साङ्ख्यमतस्य शक्तिमतस्य अन्यान्यमताः मतानि अत्र खण्डितानि वर्तन्ते समयपादे अतः समवायः एव नाङ्गीक्रियते गुणगुणिनो समवायः नैव अङ्गीक्रियते अस्माभिः जातिव्यक्त्योः समवायः घटत्वं घटे समवायसम्बन्धेन वर्तते नाङ्गीक्रियते एवञ्च समवायसम्बन्धः एव नाङ्गीकृतः तर्हि तेन सम्बन्धेन घटत्वं तत्र वर्तते इति कथम् अङ्गीकर्तुं शक्यते एवं चेत् शास्त्रादिमत्वं किं न जातिः घटे पुस्तके पुस्तकत्वं वर्तते वा न वा वर्तते अस्माकं पुस्तकत्वं नाम धर्मविशेषः पुस्तकत्वं धर्मः घटत्वं धर्मः लोचने लोचनत्वं वर्तते मनुष्ये मनुष्यत्वं वर्तते धर्मः एवञ्च एक एव धर्मः सर्वत्रापि न भवति अतः यो धर्मः लक्ष्ये व्याप्त्या वर्तते न वर्तते च अन्यत्र सधर्मः लक्षणम् इति लक्षणस्य लक्षणं यदुक्तं तत्र यो धर्मः इत्यस्य यत् सदृशो धर्मः इत्युच्यते सादृश्यसम्बन्धेन अत्र यत् शास्त्रादिमत्वं वर्तते तत् सदृशः शास्त्रादिमत्वम् अन्यस्मिन् गवि अन्यस्यां गवि वर्तते एवञ्च यावल्लक्ष्यवृत्तित्वम् इत्यस्य यत् सदृशत्वेन रूपेण अस्माभिः व्याप्तिः उच्यते न एकस्यैव धर्मस्य इदानीं धूमाग्न्योः व्याप्तिः उच्यते धूमस्य वह्नेश्च व्याप्तिरुच्यते यत्र यत्र धूमः तत्र तत्र वह्निः कुत्र वर्तते महानसं पश्यतु महानसं पश्यतु महानसे किं भवति अत्र धूमः वर्तते वह्निः वर्तते एवञ्च अत्र या व्याप्तिः वर्तते अत्र धूमपि वर्तते वह्निरपि वर्तते अत्र विद्यमाना व्याप्तिः यज्ञे कथं भवितुमर्हति तत्र विद्यमानः धूमः अपरः एव तत्र विद्यमानः वह्निः अपरः एव अत्र धूमः वर्तते अत्र वह्निः वर्तते एकैव व्याप्तिः सर्वत्रापि कथं भवितुमर्हति अतः तार्किकैः किं क्रियते तथा न यत्र यत्र धूमः तत्र तत्र वह्निः धूमत्वेन रूपेण वह्नित्वेन रूपेण सर्वेषां धूमानां संग्रहः क्रियते धूमत्वं जातिः वह्नित्वं जातिः एवञ्च धूमत्वेन रूपेण सर्वेषु धूमेषु धूमत्वं वर्तते अतः तदेव उच्यते सामान्यप्रत्यासत्या इति उच्यते ज्ञानलक्षणप्रत्यासत्तिः सामान्यप्रत्यासत्तिः इति एवञ्च सामान्यप्रत्यासत्तिः नाम जातिः एव प्रत्यासत्तिः प्रत्यासत्तिः नाम सन्निकर्षः धूमत्वरूप जाति सन्निकर्षेण सर्वत्रापि व्याप्तिः वर्तते यत्र यत्र धूमः तत्र तत्र वह्निः इति वक्तुं शक्यते इति नैयायिकैः तथा अङ्गीक्रियते परन्तु अस्माभिः पुनः धूमत्वेन रूपेण वह्नित्वेन रूपेण इत्यत्र धूमत्वं नाम किं जातिः जातिः नाम किं समवायसम्बन्धेन वर्तमानत्वं नित्यम् एकम् अनेकानुगतं सामान्यं त्वया उच्यते तन्नाङ्गीक्रियते अतः अस्माकं मते जातिर्नास्ति धर्मः वर्तते धर्मः वर्तते सर्वेषु पदार्थेषु इदानीं मनुष्येषु मनुष्यत्वं वर्तते धूमेषु धूमत्वं वर्तते एकैव धूमत्वं सर्वत्र न वर्तते भिन्नाश्च भिन्नधर्माश्च पदार्थाः निखिलापि इति श्रीमदाचार्याणां सिद्धान्तः अत एव धर्मतः भेदः नास्ति तदेव जाति तैः अस्माकं मते जातिः नाम धर्मः एव सकलेषु तत्तत्पदार्थेषु तत्तद्धर्माः भवन्ति न पुनः एकैव धर्मः सर्वत्र न भवति एकैव धर्मः सर्वत्र वर्तते इति
सः एव धर्मः जातिः इति नैयायिकैः अङ्गीकृतः अस्माभिर्नाङ्गीक्रियते अतः लक्षणस्य लक्षणम् एवं वर्तते अतः ब्रह्मणः लक्षणं किम् तदेव अतः जगज्जन्मादि अट्टकर्तृत्वं ब्रह्मणः लक्षणम् एवञ्च लक्षणं ज्ञातं वा ज्ञातम् एवञ्च अथातो ब्रह्मजिज्ञासा इत्यत्र ब्रह्मणः विचारं कर्तुम् इदानीं शक्यते यदि लक्षणमेव न ज्ञायते तदानीं किं भवति ब्रह्म नाम किम् इति न ज्ञायते चेत् कथं विचारं कर्तुं शक्यते अतः इदानीं यं कमपि अहं ब्रवीमि राबर्ट् क्लैव् वर्तते किल तद्विचारं करोतु तदानीं भवान् वदति राबर्ट् क्लैव् हू इस् दट् राबर्ट् क्लैव् वेर् इस् ही वाट् इस् हिस् क्वालिफिकेशन् एतत् सर्वं यदि न ज्ञायते तद्विचारे एक संशोधनप्रबन्धं लिखतु इति यदि अहं वदामि कथं वा लेखितुं शक्यते अतः ब्रह्मणः लक्षणं किम् इति वक्तव्यमासीत् उक्तम् एवञ्च ब्रह्म इत्यस्य किं लक्षणं जगज्जन्मादिकर्तृत्वं ब्रह्मणः लक्षणं ज्ञातम् अतः ब्रह्मणः विचारं कर्तुं शक्यते इति उच्यते अतः अनन्तरम् अतः तदसाधारणधर्मम् असाधारणधर्मवचनम् इतरभेद अनुमापकं वा लक्षणम् इतरभेदश्च लक्षणेन अनुमातुं शक्यते अतः किम् उक्तम् अतः भवद्भिः यः प्रश्नः कृतः यः पूर्वपक्षः कृतः स तु पूर्वपक्षः इदानीं निरस्तः कथम् अथातो ब्रह्मजिज्ञासा इत्यत्र ब्रह्मशब्देन जीवः एव भवितुम् अर्हति यतः योगात् रूढेर्बलीयसी इति वर्तते एवञ्च जीवे रूढिर्वर्तते अतः जीवजिज्ञासा कर्तव्या इत्येव भवेत् इति उक्तः परन्तु इदानीं तन्निरस्तं यतः ब्रह्म इत्यस्य ब्रह्मणः लक्षणं किमुक्तम् इति चेत् जगज्जन्मादिकर्तृत्वं ब्रह्मणः लक्षणम् इति उक्तम् एतत् जगज्जन्मादिकर्तृत्वं जीवे नास्ति अतः अत्र ब्रह्मशब्देन जीवः नैव ग्रहणीयः अतः उच्यते नैव एतदपि वक्तव्यम् इदानीं योऽयं प्रश्नः तेन कृतः तस्य प्रश्नस्य उत्तरं देयम् इदानीं तदानीम् अयं प्रश्नः आगच्छति नैव योगात् रूढिर्बलीयसी इति वर्तते जीवे रूढिः ब्रह्मशब्दस्य वर्तते तत्र तु योगः योगादपि रूढिः बलीयसी एवञ्च परन्तु यदि जीव इति गृह्णीमः तर्हि जगज्जन्मादिकर्तृत्वं न भवति इति उच्यते एतेन किं कुर्मः इति चेत् अतः एवम् उच्यते योगात् रूढिः बलीयसी असति बाधके किम् असति बाधके योगात् रूढिः बलीयसी यदि बाधकं किमपि न भवति तर्हि योगादपि रूढिः बलीयसी भवति इदानीं किं भवति रूढिरीत्या यदि जीवः इति यदि गृह्यते तर्हि तस्मिन् जगज्जन्मादिकर्तृत्वं न उपपद्यते बाधः भवति जीवस्य ग्रहणे अतः यद्यपि रूढिर्बलीयसी अथापि रूढिं विहाय योगेन ब्रह्मशब्दस्य विष्णुः इत्यर्थः तमेव विष्णुं स्वीकुर्मः इति एकः अर्थः इति तदेव उच्यते अत्र एवञ्च जीवे सम्भवति तस्य तत्र असामर्थ्यात् इति निरूपयीति इतरव्यपदेशात् इत्यादिना अत एव जीवात् भेदश्च अनुमीयते इतरव्यपदेशात् ओम् इति ओम् भेदव्यपदेशात् ओम् इतरव्यपदेशात् ओम् इत्यादि सूत्राणि उत्तरत्र वर्तन्ते अत्रैव तत्र एतदेव उक्तम् अतः
निरूपयीते इतरव्यपदेशात् इत्यादिना अतएव जीवात् भेदश्च अनुमीयते एवञ्च अयमपि अर्थः साक्षात् अस्माकं सिद्धः इदानीं किं सिद्धः अस्माकं ओ ब्रह्मणि जगज्जन्मादिकर्तृत्वं वर्तते जीवे जीवः नास्ति इति न ब्रूमः जीवे जगज्जन्मादिकर्तृत्वं नास्ति एवञ्च किं सम्पन्नम् ओ एवञ्च एवम् अनुमानं कर्तुं वक्तुं शक्यते इदानीं जीवः ओके जीवः न ब्रह्मा अथवा विष्णुः विष्णुः जीवभिन्नः जगज्जन्मादिकर्तृत्वात् इदमेव अनुमानम् विष्णुः पक्षः साध्यं किं जीवात् भिन्नः इति जीवात् भेदः साध्यं जगज्जन्मादिकर्तृत्वात् इति हेतुः यत्र यत्र जगज्जन्मादिकर्तृत्वं वर्तते जगज्जन्मादिकर्तृत्वं हेतुः तत्र विष्णौ हेतुः पक्षे भवेत् हेतुः पक्षे भवेत् हेतुः जगज्जन्मादिकर्तृत्वं पक्षः कः विष्णुः विष्णौ जगज्जन्मादिकर्तृत्वं वर्तते अतः पक्षधर्मता इति उच्यते अस्य किमुच्यते पक्षधर्मता हेतोः पक्षवृत्तित्वं पक्षधर्मता पक्षधर्मता भवेत् इदानीम् अहं वदामि अयं मनुष्यः बुद्धिमान् चतुष्पादात् इति उक्तम् चत्वारि पादानि किं सन्ति वा न सन्ति एव एवञ्च अत्र पक्षधर्मता नास्ति अपि च दोषः कः पक्षे यदि हेतुर्न भवति तर्हि स्वरूपासिद्धिः इति दोषः पञ्चहेत्वाभासेषु मध्ये सव्यभिचार विरोध सत्प्रतिपक्ष असिद्धि बाधिताः पञ्चहेत्वाभासाः पञ्चहेत्वाभासेषु मध्ये स्वरूपासिद्धिः आश्रयासिद्धिः व्याप्यत्वासिद्धिः इति असिद्धिः त्रिविधा स्वरूपासिद्धिः नाम पक्षे हेत्वभावः स्वरूपासिद्धिः एवञ्च पक्षे अयं मनुष्यः अत्यन्तं बुद्धिमान् शृङ्गित्वात् इति यदा अहं वदामि एवं अतः शृङ्गित्वं मनुष्ये नास्ति पक्षधर्मता नास्ति चेत् स्वरूपासिद्धिः भवति एतत् विषयः अतीव महत्वपूर्णः अतः एव तर्कसङ्ग्रहे कक्षे भवान् कृपया हेत्वाभास पञ्चहेत्वाभास करोमि समीचीनं भवति एवम् अन्यथा किं भवति अतिव्याप्तिः अव्याप्तिः असम्भवः नाम कः तद् आवश्यकं भवति पञ्चहेत्वाभासानां निरूपणं भवति एवम् अनन्तरं व्याप्तिः भवेत् पूर्वपक्षव्याप्तिः सिद्धान्तव्याप्तिः इति वर्तते एतत् सर्वं तत्रैव लिखितं पुस्तके तत्र हेतुसमानाधिकरण साध्यसमानाधिकरण हेतुव्यापकसाध्यसमानाधिकरण्यं व्याप्तिः हेतुव्यापकसाध्यसमानाधिकरण्यं व्याप्तिः इति व्याप्तेर्लक्षणम् अर्थात् हेतुतावच्छेदकसम्बन्धावच्छिन्न हेतुतावच्छेदकावच्छिन्न हेतुनिष्ठ आदेयता निर्मित अधिकरणतावद्वृत्ति अत्यंताभाव अप्रतियोगी साध्यतावच्छेदकसम्बन्धावच्छिन्न साधितावच्छेदकावच्छिन्न साध्याधिकरण वृत्तित्वं सिद्धांत व्याप्तिः यदि भवान् शक्नोति तर्हि वयं अद्य एव तर्कसङ्ग्रह कक्ष्य
कक्ष्यां कर्तुं शक्यते भविष्यति किन्तु सार्ध एक सार्ध एकादशवादने नो नो सार्ध एकादश सार्धद्विवादने एकवादने सार्धद्विवादनतः अहं अन्यत्र व्यस्तः सार्ध एकवादने सार्धद्विवादनतः द्विवादनपर्यन्तं कर्तुं शक्यते एकवादनतः सार्ध एकवादनतः सार्धद्विवादनपर्यन्तं कर्तुं शक्यते भवतु अद्य एव मम सर्व इतः वयमपि परमपि भविष्यामः। सर्वदा भवति मम अवकाशः नास्ति इति न यदा कदापि भवति एतत् विषयः महत्वपूर्णः एवम् एवम् Сегодня таргосанграх с часу 30 до 2:30, если кто-то может прийти, с часу 30. तथा वक्तुं शक्यते Сегодня будет с переводом таргосангра. तदभूत् अनन्तरं पुनः गोविन्दभाष्यं जन्माद्यस्यतः इत्यत्र तत्रापि जन्मादि इति तदेव ह्यः उक्तं तद्गुणसंविज्ञानबहिर्विना जन्मस्थितिभङ्गादि बोध्यते जन्मस्थिति लय नियमनज्ञानाज्ञानबन्धमोक्षाः इति तत्र स्वीकर्तव्यम् अस्य चतुर्दशभुवनात्मकस्य विरिञ्च्यादि स्थावरानन्तकर्तृभोक्तुयुक्तस्य नानाविधकर्मफलायतनस्य जीव अतर्क्य अचिन्त्य विचित्रतरस्य विश्वस्य यतो यस्मात् परात्वा अविचिन्त्य शक्तिकात् यतः इत्यस्य अविचिन्त्य शक्तिकात् स्वयं कर्त्रादिरूपात् उपादानरूपात् च जन्मादि भवति तद्ब्रह्म जिज्ञास्यम् इति सूत्रद्वयं स्वीकृत्य अर्थः उपवर्णितः हरि ओम् इति उक्तं वा उपलब्धं नैव उपलब्धं वा उपलब्धं किन्तु विज्ञानं ब्रह्म तत्र नैव नेक्स्ट् पेज् मध्ये 59 58 नीचे 58 नीचे जन्मादि इति तदभूत् किल अविचिन्त्य शक्तिका स्वयं कर्तादिरूपाद् उपादानरूपाच्च जन्मादि भवति तद्ब्रह्म अत्र जिज्ञास्यम् इत्यर्थः तावत्पर्यन्तम् अभूत् अनन्तरं भूम आत्मशब्दो व्याप्तिगुणयोगेन भगवति मुख्यवृत्तौ भूमादिकरणे वाक्यान्वयादिकरणे च तथैव निर्णेष्यमानत्वात् ब्रह्मशब्दस्तु निस्सीम अक्षयगुणयोगात् तत्रैव वर्तते अदकस्मादुच्यते ब्रह्मेति बृहन्तो ह्यस्मिन् गुणाः इति अथर्व शिखामण्याम् उक्तम् अतः श्रौत निर्वचनात् अतोऽयं तत्रैव मुख्यः ततो अन्यत्र तु तद्गुणांश योगात् भक्त एव न भाक्त एव राजादिवत् भक्तः अन्यः संस्कृतभाषायां भाक्तः अन्यः भक्तः कथं वर्तते भक्तः नाम भक्तियुक्तः भक्तः भाक्तः नाम भक्तिरूपवृत्त्या बोधितः भाक्तः भक्तिः नाम यद्यपि शास्त्रे भक्तिः नाम वृत्तिः अर्थात गौणवृत्तिः इत्यर्थः लक्षणावृत्तिः इत्यर्थः लक्षणावृत्तेः भक्तिः इति संस्कृतभाषायाम् उच्यते अतः लक्षणावृत्त्या बोधितः अर्थः भाक्तः तत्र भक्तः न भवेत् भक्तः न तत्र प्रिंट मिस्टेक् एवं सर्वत्र प्रिंट मिस्टेक् वर्तते अति वर्तते
एवं मयैव अस्य समीकरणं कर्तुं शक्यते। हा, यदि एतत् सर्वं यदि ज्ञायते तर्हि एव कर्तुं शक्यते, अन्यथा न भवति। भक्तः एव न, भाक्तः। भाक्त एव राजाधिपत्। यतः इदानीं भवन्तम् उद्दिश्य वदन्ति, ए महाराजः। किं महाराजः नाम? महाराजः इदानीं कुत्रापि नास्ति एव। अत्र उत्तरप्रदेशे किं कुर्वन्ति? महाराज इति शब्दं कुत्र प्रयोगं कुर्वन्ति? यः पाकं करोति किल, तस्य महाराज इति वदन्ति। किं कथं वा अयं महाराजः संवृत्तः? परन्तु भाक्तप्रयोगः तदेव अत्र उच्यते। भाक्त एव राजाधिपत्। अस्माकं गृहे यः कोऽपि भवति पुत्रः, अयं राजा वर्तते इति उच्यते। किमयं देशस्य राजा वा? अस्माकं गृहस्यापि अयं राजा न, परन्तु एवमेव प्रीत्या राजा इति व्यवहारः क्रियते। राजा अत्र आगच्छतु, महाराजा अत्र आगच्छतु, महाप्रभो अत्र आगच्छतु। महाप्रभुः कः? श्रीकृष्णः एव लोके महाप्रभुः, अन्ये कोऽपि प्रभुः नास्ति। तदेव उच्यते अत्र। अतः अत्र किमुच्यते इदानीम् इति चेत्, इदानीम् अन्यासां शङ्कानाम् इदानीम् उत्तरं दीयते। इदानीं किमिति? भूमा ओम यो वै भूमा तत्सुखम् इति विषयवाक्यं स्वीकृतम्। तत्र भूमा शब्दः जीवे वर्तते इति भवद्भिः शङ्का पूर्वं कृता। तदुच्यते भूमा एवम् आत्मावारे द्रष्टव्यः, श्रोतव्यः, मन्तव्यः इत्यत्र आत्मा शब्दः जीवे वर्तते इति प्रश्नः कृतः, सन्देहः तत्र प्रकटितः। तस्य उत्तरमपि दीयते। भूमा एवम् आत्मशब्दो, भूमात्मशब्दो व्याप्तिगुणयोगेन भगवति मुख्यवृत्तौ, भगवति एव मुख्यवृत्त्या विष्णौ एव भूमशब्दः आत्मशब्दः वर्तते। कुतः? भूम इत्यस्य अर्थः आत्मा इत्यस्य अर्थः च व्याप्तिगुणः, अर्थात् सर्वत्र व्याप्तत्वं, सकलगुणपरिपूर्णत्वम् इत्यर्थः। भूमा इत्यस्य अनन्तसुखवत्वम् इत्यर्थः। सुखं कुत्र वर्तते? ब्रह्मणि वर्तते, जीवे वर्तते वा? नैव। व्याप्तत्वं कुत्र वर्तते? आत्मा इत्यस्य अर्थः कः? अततीति आत्मा, इति आत्मा। अतति मीन्स्, अतति इत्यस्य शब्दस्य धातोः अतति व्याप्तौ इत्यर्थः। व्याप्तौ, सर्वत्र व्याप्तः, अतः आत्मा इति उच्यते आत्मशब्दस्य। ओम आत्मेति तु उपगच्छन्ति ग्राहयन्ति च इति ब्रह्मसूत्रं वर्तते। चतुर्थाध्याये प्रथमसूत्रं, चतुर्थाध्याये चतुर्थपादे, अत्र भवतां पुस्तके स्यात्, अत्र नास्ति, अन्यत् पुस्तके अत्र वर्तते। ओम आत्मेति तु उपगच्छन्ति ग्राहयन्ति च। तत्र आत्मशब्दप्रयोगः कुत्र वर्तते? आत्मा इत्यस्य स्वामी इत्यर्थः, सर्वत्र व्याप्तः इत्यर्थः। अतः आत्मशब्दस्य अर्थः जीवे रूढः न भवति। योगः भगवति वर्तते, रूढिरपि वर्तते इति उत्तरत्र भूमादिकरणम् इति वर्तते। भूमादिकरणे एवम् आत्मादिकरणे अपि वर्तते। तत्र रूढिरेव वर्तते। भगवती भूमशब्दः आत्मशब्दस्य च रूढिरेव वर्तते इति समर्प्यते अस्माभिः। रूढिः नाम रूढौ पुनः द्वैविध्यम्, अग्नरूढिः विद्वद्रूढिः इति।
अग्नरूढिः अन्यत्र स्यात् विद्वद्रूढिः भगवती वर्तते विद्वाद्रुतिः अनुसारेण हाँ आत्मशब्दः हाँ भगवान् एवम् एवम् एतत् सर्वम् अत्यन्तं समीचीनं वर्तते वर्णयितुं न शक्यते चतुर्थाध्यायः A1 A क्लास् अत्र पुनः समन्वयः क्रियते परन्तु चतुर्थाध्याये प्रमेयविषयाः सन्ति प्रमेयसम्बद्धाः विषयाः अत्र जीवः कथं मोक्षं प्रति गच्छति तस्य मार्गः कः कथं गच्छति कं कं लोकं प्राप्य अनन्तरं गच्छति इत्यादिकं सर्वमपि उच्यते चतुर्थाध्याये अतः प्रथमसूत्रमेव किम् ओम आवृत्तिः असकृदुपदेशात् ओम इति प्रथमसूत्रे अतः किमुच्यते एकवारम् आवृत्तिः अर्थात् केचन अस्माकं भागवतं श्रुत्वा वदन्ति भागवतं भागवतपुराणम् इदानीं वा हे बहुधा अस्माभिः भागवतपुराणं श्रुतं पुनः कुतो वा भागवतपुराणं प्रति आगमनं मया श्रुतं तथा न आवृत्तिः पुनः पुनः भागवतादिकं श्रवणीयम् असकृदुपदेशात् असकृत् श्रुतिषु उपदेशकृतः आत्मा इत्येवोपासितव्यः तद्विजिज्ञासस्व तद्ब्रह्मेति इति जिज्ञासाया वर्तते बहुषु स्थलेषु बह्वीषु श्रुतिषु बहुषु स्थलेषु उपासिता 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 इति जिज्ञासितव्यः इति बहुवारम् उक्तं कुतः उक्तम् एकवारं यदि उच्यते अस्माकं न ज्ञायते वा ज्ञायते बहुवारकथनात् बहुवारम् अस्माभिः पुनः पुनः श्रोतव्यमेव न एकवारम् तदेव उच्यते ज्योतिष्टोमेन स्वर्गकामो यजेत इति श्रुतिर्वर्तते ज्योतिष्टो यस्य पुरुषस्य स्वर्गे इच्छा वर्तते सः पुरुषः ज्योतिष्टोमयागं कुर्यात् इति वर्तते तत् पुनः अस्मिन् जीवे अस्मिन् अस्माकं जीव अवधौ एकदैव ज्योतिष्टोमयागः करणीयः तावता अलम् पुनः पुनः ज्योतिष्टोमयागः करणीयः इति नास्ति परन्तु श्रवणमनननिधिध्यासनादिकं वारं वारं कर्तव्यम् एकवारम् अभूत् वा पुनः एकवारम् इति यावत्पर्यन्तं मरणपर्यन्तं तदेव भागवते उक्तम् पिबत भागवतं रसम् आलयम् लिंगदेहभंगपर्यन्तं लिंगदेहस्य लयपर्यन्तं पिबत भागवतम् अतः मुहुः तत् पातव्यम् इति वर्तते अतः अत्रैव तृतीयसूत्रमेव ओम आत्मेति तु उपगच्छन्ति ग्राहयन्ति च ओम इति ब्रह्मसूत्रम् आत्मा इति शब्दः भगवती एव वर्तते आत्मा इति शब्दस्य पुनः मनः अंतःकरणम् इत्यादि बहवः अर्थाः सन्ति परन्तु आत्मशब्दः प्रधानतया विद्वद्रूढ्या भगवती एव वर्तते एवं भूमा शब्दोऽपि भगवती एव वर्तते अभूद्वा हरे नमः हरे नमः